కళ్యాణోత్సవ సేవా సంకల్పం చెప్పబడుతుంది. అందరూ శ్రద్ధగా స్వామిని ప్రార్థిస్తూ సంకల్పాన్ని పలకాలి. శ్రీహక్కాంతాయ కళ్యాణ నిథయే నిథయేర్థినాం శ్రీ వెంకట నివాసాయ శ్రీనివాసాయ తే నమః శ్రౌత స్మార్త ఆదికం కర్మ నిఖిలం येन सूत्रितं तस्मै समस्त वेदार्थ विदे विखनसे नमः शुक्लांबरधरं विष्णुं शिशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्व विघ्नोपशान्तये श्री गोविंद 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 अथ भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्थे श्री श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे आदिवराक्षेत्रे वेंकटाचले कल्याणमंडपे भगवत भागवत आचार्याणां सन्निधौ एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियः पतेः पुरुषोत्तमस्य श्रीमते अखिलांडकोटि
బ్రహ్మాండ నాయకస్య శ్రీభూ నీలా సమేత శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవ కర్మాంగం అస్య యజమానస్య. అందరూ మీ గోచండి, మీ పేరుని, మీ ధర్మపత్ని పేరుని, మీ పిల్లల పేర్లని, మీ కుటుంబ సభ్యుల పేర్లని అందరూ మనసులో స్మరించి స్వామివారిని మనసారా ప్రార్థించండి. అందరూ చెప్పండి. మమ సహ కుటుంబస్య సబాంధవస్య సపరివారస్య క్షేమస్థైర్య ధైర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం సత్సంతాన సౌభాగ్య సిద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వ అనుకూల సిద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామినః వైవాహిక కళ్యాణ మహోత్సవం శ్రీ వైఖానస భగవచ్ఛాస్త్ర మార్గేణ ఆచార్యముఖేన అహం కారయిష్యే. సర్వం శ్రీ శ్రీనివాస అర్పణమస్తు. सूत्राणामन्यक्लुप्तानां नेत्रं यच्चस्तटीकृतं सूत्रं वैखान संबंधे भगवत्कर्मसूचकं नारायणः पिता यस्य माता चापि हरिप्रिया भृक्वादिमनयः शिष्यास्तस्मै श्रीविकनसे नमः. ओम भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन् ध्यात्वा भगवत्कर्म करिष्यामि तद्भगवाननुमन्यतां प्राणानायम्याम्. अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चावतार स्वरूपस्य श्री भूनीलासमेत श्री श्रीनिवास स्वामिनः वैवाहिक महोत्सवाक्यन्तकर्मणि स्तण्डिलपरिधिपरिस्तरण सर्वोपकरण सुत्यर्थं सर्वत्र प्रोक्षणार्थं शुद्धि पुण्याहवाचनाख्यङ्कर्मकरिच्यन्नादो निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेन आराधनाख्यञ्जकरणीतरङ्गकरकाराधनं करिष्ये. ओम धारासुरप्तशुनमानशेषु दरत्तर्च परिपूरितेषु पोभिगृह्णन् प्रतिमादकृष्णे गृणोमि दत्ताकं चित्रकं सुधर्मा जिरमा पश्यमा शपथमा शान्ता शान्तरमा शुभा शपथमा पूता पुतरमा पुण्या पुण्यतमा मेध्या मेध्यतमा अमृता अमृतरसाः पूता ब्रह्म पवित्रेण पूता सूर्यस्य रश्मिभिः येते शतंवरुणये सहस्रं यज्ञया पाशापितरा पुत्रा तेभ्यो न इन्द्रस्य पितोदविष्णुर्विश्वे देवा अमञ्जन्त मरुतस्वस्या अस्मिन् कुम्भे ओं वरुणमावाहयामि प्रचेतसमावाहयामि रक्ताम्बरधरमावाहयामि यातस्पतिमावाहयामि वरुणाय नमः. आसनं समर्पयामि.
वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः पुष्पाणि समर्पयामि वरुणाय नमः प्रचेतसे नमः रक्ताम्बरधराय नमः यातस्पदये नमः वरुणाय नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुधीश्वराय विद्महे पाशहस्ताय धीमहि तन्नो वरुणः प्रचोदयात् वरुणाय नमः सर्वोपचारान् समर्पयामि आदौ निर्विघ्नेन परिसमा आवाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं शङ्करकरसमन्वितं जयापदं शृङ्गकेतं सुपुष्परवाहनं पूर्वाषाढोद्भवं देवं दक्षिणामुखमर्चयेत् ओम आग्नेयस्मादजामहे त्वा विश्वे सदात्तं महितोऽनुशम्भो वैराजन्ते धोतन्यसत्तां प्रेष्याम देशो विपधानामनादर्यामे सस्तान्तरिता दधात् पद्माकारमण्डले बोम्बोः विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानुभागिनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जयामावाहयामि सूत्रपतिरिका समेत श्री विश्वक्सेनाय नमः आसनं समर्पयामि विश्वक्सेनाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्सेनाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानुभागिने नमः सूत्रवत्यै नमः जयायै नमः सूत्रपतिरिका समेत श्री विश्वक्सेनाय नमः पुष्पाणि समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणः तस्माद्राज्यमुपासीत कर्मणां विघ्नशान्तये आरम्भे कर्मणां पुष्टिं विज्ञानां प्रसमाप्तिना कुर्यात् सपरिवारस्य विश्वक्सेनस्य पूजनं भवद्भिः अनुज्ञातः सुपुण्यं पुण्याहं वाचयिष्ये वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्ति सुप्रोक्षितम् अस्तु प्रजापति प्रजदां प्रजापतिः शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु नीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु नीतयः शुभानि वर्धन्तां शुभानि शां यन्तु घोराणि शां यन्तु पापानि शां यन्तु नीतयः शुभानि वर्धन्तां शुभानि ओम अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रिधा निदधे पदं समूढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यति यतो व्रतानि पस्पशे इन्द्रस्य यद्यस्सखा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूरयः दिमेव चक्षुरातनं तद्विप्रासो विपण्यमोजाग्रभागं सस्समिन्धते विष्णोर्यत्परमं पदं द्रविणोदाद्रविणसस्वरस्य त्रिविनोदास्सनरस्य प्रियं सते द्रविणोदा वीरपदे मिषन्न द्रविणोधारा आसते दीर्घमायुः यत्पुण्यं नक्षत्रं तद्भट्कुर्वीतोपव्युषं यदा मयि सूर्यपदेति अथ नक्षत्रं नयति यावत् तत्र सूर्यो गच्छेत् यत्र जघन्यं पश्येत् तावत् कुर्वेद यत्कारी स्यात् पुण्याः एव कुरुते ॐ भूः भूर्भुवस्वरमस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिदासमेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाक्यञ्चकर्मणि सर्वत्र प्रोक्षणार्थं पुण्याहं भवन्तो भ्रमन्त पुण्याहं कर्मणोऽस्तु स्वस्ति न इन्द्रो वृद्धश्रवा स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति न बृहस्पतिर्दधात् पूर्वोक्तजमानाय पुण्याहं स्वस्तिं भवन्तो भ्रमन्त कर्मणि स्वस्ति नृध्यास्म हव्यैर्नमसोपसत्या मित्रं देवं मित्रधेयन्न अस्ति अनुराधान हविषा वर्धयन्तः सितञ्जीवेम सरतस्समीराः पूर्वोक्तकर्मणि पूर्वोक्तजमानाय पुण्याहं भवन्तो भ्रमन्त कर्मर्ध्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः आपोहिष्टामयो भवस्तानपूर्जे तथातन महेरणाय चक्षसे यो वश्यवतमोरसस्तस्य भार्यते हनः उषतीरव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्वथ आपो जनयथा जनः ॐ पवमानस्सुवर्जनः पवित्रेण विदर्शनिः यः पोता स पुनातुमा पुनन्तमा देवजनाः पुनन्तमनबोधिया पुनन्त विश्व आमः जातवेदः पवित्रवदे पवित्रेण पुनाहिमा शुक्रेण देवनीत्यते अग्ने कृत्वा क्रतुकुम्भ्रन् यत्ते पवित्रमर्चिषि अग्ने वितदमन्तरा ब्रह्मदेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवे पुनते देव्यागात् यस्ये भक्मेस्तनमो वेदपृष्ठाः तया मदन्तस्सदमार्त्येष वयग्स्यामवतयोरयीनां वैश्वानरो रश्मिभिर्मा पुनात् वातः प्राणिनी शिरोमयो भूः द्यावा पृथिवी पयसापयोभिः अर्तावरी यज्ञये मापुनीतां बृहद्भिः सवितस्त्रुभिः वरिशिष्टैर्ते पवन्मभिः अग्ने दक्षैः पुनाहिमा येन देवा अपनुता येनापो दिव्यं कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानी दध्येति ऋषिभिः संभृतगं रसम् सर्वगं सबूतमस्याति सुदिनं मातरिश्वन पापवाणीर्यो अध्येति ऋषिभिः संभृतगं रसम् तस्मै सरस्वती दुहे
क्षीरकं सर्पिर्मधोदकं पापमानी स्वस्त्यगणीः सुदुःखाहि पयस्तेः ऋषिभिः संहृतोरसः ब्राह्मणेष्वमृतकं हितं पापमानीर्तिशन्तुनः यमल्लोकमथो अमं कामान् समर्थयन्तुनः देवैर्देवैः समाभृताः पापमानी स्वस्त्यगणीः सुदुःखाहि घृतश्चितः ऋषिभिः संहृतोरसः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पापमान्यः पुनन्तवा प्राजापत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहि इन्द्रस्य नीते सहवा पुनात् सोमस्वस्त्यावरुणः समीच्या यमो राजा प्रमृणाभिपुनातमा जातवेदा मूर्तिगिन्त्या पुनात् तच्छंयोरावृणीमहि गातुं यज्ञाय गातुं यज्ञपतये दैमी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः मूर्ध्वञ्जिगातभेषणं शन्नो अस्तुद्विपदे सञ्जतुष्पदे ॐ शान्ति शान्ति शान्तिः ओम प्रात्यान्तिषि देवार्त्वजो मार्जगिन्तान् दक्षिणायान्तिषि मासाः पितरो मार्जगिन्ताम् प्रतीत्यान्तिषि गृहाः पशवो मार्जगिन्तामुदीत्यान्तिस्याप वोषधयो वनस्पतयो मार्जगिन्ताम् ऊर्ध्वायान्तिषि यज्ञः संवत्सर यज्ञपदर्मार्जगिन्तामदोधराधरैर्नायेभ्यो मार्जगिन्ताम् अनोरणीयान् महदो महीयानात्मा गुहायां निहितोऽस्य दन्तः तमकृतं पश्यति वेदशोको धातुप्रसादान् महिमानमीहं सप्त प्राणा प्रभवन्ति तस्मात् सप्तार्चितः समिधः सप्त दिक्वाः सप्त इमे लोका ये चुचरन्ति प्राणा गुहाशयान् निहिताः सप्त सप्ता वरुणाय नमः विश्वक्सेनाय नमः पुनः पादर्घ्याचमनीयं समर्पयामि विश्वक्सेनाय नमः यदा सुखं यदा स्थानं प्रवेशयामि शोभनार्थं क्षेमाय पुनरागमनाय च महोत्सवाकिन्यकर्मणि प्रतिसरबन्धनदेवताराधनं करिष्ये ओं यमर्पयन्ति मनयो हविर्योजो हि दानर्वधा विराजन् तम्मयदोषा यस्याननाग्नं विपणानि पतन्तु ओं शेषमावाहयामि सहस्रशीर्षमावाहयामि अनन्तमावाहयामि नागराजमावाहयामि रक्षासूत्राधिष्ठानदेवताभ्यो नमः शेषाय नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि गुडोपहारं निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि
ఓం స్వస్తి నో మిమీతామశ్వినాభగ స్వస్తి దేవ్యదేతర నిర్వణాః స్వస్తి పూషా అసూరో దధాతన స్వస్తి ద్యావా పృథివీ సూచేతునా స్వస్తయే వాయుమపప్రవామహే సోమం స్వస్తి భవానస్య యస్పతేః బృహస్పతిం సర్వాగణం స్వస్తయే స్వస్తయా ఆదిత్యాసో భవంతు నః విశ్వే దేవానో అద్య స్వస్తయే వైశ్వానరో వసూరగ్ని స్వస్తయే దేవా మంత్రభవ స్వస్తయే స్వస్తి నో రుద్రపాత్వం హాసః స్వస్తి మిత్రావరుణా స్వస్తి మధ్యే రేవతే స్వస్తి న ఇంద్రస్యాగ్నిస్య స్వస్తి నో అదితే కృధి స్వస్తి బంధామనూజేమ సూర్యాచంద్రమసా వివ పునర్తథదాజ్ఞాదాజానతా సంగామేమహి స్వస్త్యయానంతార్క్షమరిష్టనేమిం మహద్భూతం వాక్యసుదేవతానాం అసూరగ్నమింద్రాసగం సమత్సు బృహత్యశోనావామివారోహేమ అంభోముచా మాంగిదా సంగయం స్వస్త్యాత్రేయం మనసా జతార్క్ష్యం ప్రియాతమానిశరణం ప్రబध्ये స్వస్తి సంబాధేష్వభాయన్ అస్తే శుభాగం శుభాం
ब्रह्माण्डनायकस्य श्री भूनिला समेत श्रीनिवासस्वामिनः वैवाहिक महोत्सवाग्निकर्मणि औपासनाग्नौ अग्नि प्रतिष्ठापनं करिष्ये ये तोन्विन्द्रं स्तमाम शुद्धं शुद्धेन साम्ना शुद्धैरुक्थैर्वा प्रध्वांशं शुद्ध आसीर्वान् ममक्ते इन्द्रशुद्धो न आगहि शुद्धः शुद्धाभिरूतभिः शुद्धोर्यं निधार्य शुद्धो ममत्ति सौम्यः इन्द्रशुद्धो हिनोर्यं शुद्धो रत्नानि दाशुने शुद्धो रत्नानि देवहूतिः दैव्याहूता रावणजन्तपूर्वेरिष्टा स्यामधर्मा सुवीराः मह्यं यदन्त मम जानः व्याकोतिः सत्यामनसो मे अस्ते येन मानिकाङ्कतमच्चनाहं विश्वे देवासो अधिपूजदामि देवी षडर्वैर्रणकृणोत विश्वे देवास यहवीरयत्थं महास्महि प्रतिगामादनोभिर्मारधामद्विषते सोमराजन् जातवेदो भुवनस्य रेतयः जन्ततपसो इत्यनिष्यते भूः घृतप्रदीको कृतयो निरग्निकृतैः समिद्धो कृतमस्यान्नम् घृतपृशस्त्वादरितो वहन्ति घृतं पिबन् सुखिराजिक्षदेवान् अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसवितः प्रसुमा ब्रह्मजिज्ञानं प्रथमं परस्ताद्विषीमतस्सुरुजो वेन आवः समुद्रया पुपमा अस्य विष्टा सदश्च यो नमसदश्च ॐ भूब्रह्मणमावाहयामि प्रजापतिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मणे नमः इदमासनम् सोमो धेनुकं सोमो अर्वन्तमाशकं सोमो वीरङ्करवन्यन्द्रात् साधन्यं विदत्यकं सभेकं विदस्त्रवणं योन्द्रास तस्मै ॐ भूस्वममावाहयामि ॐ भुवर्जिज्ञाङ्कमावाहयामि भोगं सवरिन्दमावाहयामि ॐ भूर्भुवस्वश्चन्द्रमावाहयामि सोमस्य इदमासनं ब्रह्मणे नमः सर्वोपचारान् समर्पयामि सोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयिज्ञं देवतावर्धयित्वन्नागस्य पृष्ठेयमानोऽस्ति सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं किरमानं च धीः ॐ प्रोक्ष्यामि सोम प्रोक्षिष्यामि प्रोक्षयिज्ञं देवतावर्धयित्वन्नागस्य पृष्ठेयमानोऽस्ति सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं किरमानं च धीः ॐ प्रोक्ष्या पवित्रे स्तो वैष्णव्ये स्तो यज्ञये स्तो वायुभूते स्तो विष्णोर्मनसा भूते स्तो यज्ञस्य पावने स्तः परशर्ष पवित्रे स्तो वैष्णव्यो देवसवितप्रथमपनात् तच्छिद्रेण पवित्रेण पथो सूर्यस्य रश्मिभिरापो देवीरग्रे पुमो अग्रे गुमोऽग्रियमं यज्ञं यदाग्रे युष्मानिन्द्रो वृणीतपुत्रतूर्ये यूयमिन्द्रमवृणीर्थं पुत्रतूर्ये प्रोक्षितास्था विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि गन्धर्वोऽसि विश्वावसुर विश्वस्मादीशतो यजमानस्य परिधि त्रिडयीडितः ब्रह्मण्णवप्रणीष्यामि यजमानवाचं यच्छा प्रणययज्ञं देवतावर्धयित्वन्नागस्य पुष्टे यजमानोऽस्ते सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं यजमानं च धीः ॐ प्रणया सोमावप्रणीष्यामि यजमानवाचं यच्छा प्रणययज्ञं देवतावर्धयित्वन्नागस्य पुष्टे यजमानोऽस्ते सप्तर्षीनागं सुकृतां यत्र लोकस्तत्रेमं यज्ञं धीः ॐ प्रणया वप्रणयितसमप्रणयित्वापो देमी प्रणयानि यज्ञकं सुखं साधयन्तनः प्रजापतिमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निमावाहयामि सोममावाहयामि अग्निशोममावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसूनावाहयामि मरुतावाहयामि रुद्राणावाहयामि आपावोपस्पृश्या श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यानावाहयामि वाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोममावाहयामि औपासनीज्ञमावाहयामि यज्ञदेवतविश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिगेरुष्टनिर्वभामि ब्रह्मणेरुष्टनिर्वभामि इन्द्रागेरुष्टनिर्वभामि अग्नयेरुष्टनिर्वभामि सोमागेरुष्टनिर्वभामि अग्नयेरुष्टनिर्वभामि सोमागेरुष्टनिर्वभामि अग्निशोमाभ्यां रुष्टनिर्वभामि प्रजापतिगेरुष्टनिर्वभामि ब्रह्मणेरुष्टनिर्वभामि इन्द्रागेरुष्टनिर्वभामि वसुभ्योरुष्टनिर्वभामि मरुद्भ्योरुष्टनिर्वभामि रुद्रेभ्योरुष्टनिर्वभामि आपावोपस्पृश्याम् श्री महाविष्णुवेरुष्टनिर्वभामि बृहस्पतिगेरुष्टनिर्वभामि मित्रागेरुष्टनिर्वभामि वरुणागेरुष्टनिर्वभामि आदित्येभ्योरुष्टनिर्वभामि अस्भ्यां पूष्णेरुष्टनिर्वभामि कक्षागेरुष्टनिर्वभामि कक्षदेवतसोमागेरुष्टनिर्वभामि औपासनयज्ञागेरुष्टनिर्वभामि यज्ञदेवतविश्वेभ्यो देवेभ्योरुष्टनिर्वभामि सर्वदेवेभ्योरुष्टनिर्वभामि आद्यं तृप्यथिस्रयामि चरं तृप्यथिस्रयामि अग्ने द्योतिरसि समितसि स्वाहा अमृतमसि वारुणमसि अंतरितकं रक्ष अंतरिता अनातयः प्रत्युष्टकं रक्ष प्रत्युष्टा अनातयः चित्पतिस्थापनात् तच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा वाक्पतिस्थापनात् तच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा देवस्वादिपदापनात् तच्छिद्रेण पवित्रेण वधो सूर्यस्य रश्मिभिः स्वाहा करसम्पूर्णावासमिधो गृहीत्वा मूलाग्राभ्यां कृतं स्पर्शयित्वाभ्यर्च्य अक्षत आज्य चरुभिः इमामे अग्निष्टकाधेनवः सन्त्वेकाच सिदञ्च सहस्रञ्च
न्यार्बोधं च समुद्रस्य मध्यञ्जान्तस्य परार्थस्य इमामे अग्नैष्टका धेनवः सन्ति इन्द्राय नमः अग्नये नमः यमाय नमः निरृतये नमः वरुणाय नमः वायवे नमः कुबेराय नमः ईशानाय नमः अग्नये नमः जातवेदसे नमः सोचसे नमः जराप्रभवे नमः विसर्पिणे नमः वैश्वानराय नमः जातवेदसे नमः अदितेन मन्यस्मा हनुमतेन मन्यस्मा सरस्वतेन मन्यस्मा देवसविरः प्रसुवा षष्टिशतसहस्राण्यगितमक्षयमर्पदमानया अयन्त यद्म आत्मा जातवेदस्ते नेत्यस्ववर्तस्वजेत्तवर्तगिदास्मान् प्रजगा पशुभिर्ब्रह्मवर्चसेनान्नाद्येन समेधयस्माः वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नैऋत्यादीशानान्तं इन्द्राय स्वाहा अग्नये स्वाहा सोमाय स्वाहा अग्निसोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपवोपस्पृश्य श्री महाविष्णवे स्वाहा बृहस्पतये स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा अश्विभ्याग स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा कक्षदेवत सोमाय स्वाहा औपासनयज्ञाय स्वाहा यज्ञदेवत विश्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा द्रव्याभिगार्या ओं भू स्वाहा ओं भव स्वाहा ओं सव स्वाहा ओं भूर्भुव स्व स्वाहा अदितेन मम गुस्ताः हनुमतेन मम गुस्ताः सरस्वतेन मम गुस्ताः देवसमिदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीयपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः महिमाहिक महोत्सवाग्निजग्रमणे औपासनाग्नौ आघारान्ते स्वरमन्त्र अक्षरक्रिया दोष प्रागचित्तार्थमतो देवादिषट्मैष्टमहोमं होष्ये अदितेन मन्यस्वा हनुमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमिदप्रसुवा ओम अतो देवा अवन्तनो यदा विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा इदं विष्णुर्विचक्रमे त्रेधा निदधेवदं समूढमस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोमा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णोः कर्माणि पश्यतो प्रधानि पुष्पे इन्द्रस्य इत्यसखा स्वाहा तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिमे वचक्षुरादरग् स्वाहा तद्विप्रासोऽपि मन्यमो जाग्रभागं सस्यमिन्धरे विष्णोर्यत्परमं पदग् स्वाहा ओं भू स्वाहा ओं भव स्वाहा ओं सव स्वाहा ओं भूर्भुवः स्वः स्वाहा अदितेन मम गुस्ताः हनुमतेन मम गुस्ताः सरस्वतेन मम गुस्ताः देवसवितः प्रासामीः దేవుడు దేవియునదే తెరదీయరే పువ్వుల దండలు తీసి పువ్వులీయరే గక్కన మేలుకొని ఉన్నతి మొక్కలు చూచేరొకరొకరు పన్నీరందియరే పావడలు నందియరే గన్నర కాళాంజి దగ్గర బట్టరే పువ్వుల దండలు తీసి పువ్వులీయరే
నగవులు నగుకొంటా నంటున లేచి కూచుండి ఒగి కురులు దిద్దేరు ఒకరొకరు నగవులు నగుకుంటా నంటున లేచి కూచుండి పొగి కురులు దిద్దేరు ఒకరొకరు తగనత్తాలు చూపరి తతితో బాగాలియరే తగనత్తాలు చూపరి తతితో బాగాలియరే మొగరుదేర కస్తూరి ఉండలియరే దేవుడు దేవియునదే తెరదీయరే పూల దండలు తీసి పువ్వులియరే तस्मै समस्तवेदार्थविदे विकनसे नमः। ओम अथ भगवतो महापुरुषस्य श्रीमदादिनारायणस्य अचिन्त्यापरिमितशक्त्या भ्रियमाणस्य महालोकस्य मध्ये परिभ्रममाणानाम् अनेककोटिब्रह्माण्डानाम् एकदमे पृथिव्यप्तेजो वायुव्याकाश अहङ्कार महदव्यक्ताख्य सप्तावरणैरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्ताष्टदिक्कजो परिप्रतिष्ठितानाम् अतल वितल सुतल तलातल रसातल महातल पातालाख्य सप्तलोकानाम् ऊर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अथो भागे महानालायमानस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिरे ऐरावतपुण्डरीकवामनकुमुदाञ्जनपुष्पदन्तसार्वभौम सुप्रतीकाख्य अष्टदिग्दण्डि शुण्डादण्डोत्तम्भिते अमरावते तेजोवते संयमने रक्षोवते सिन्धुवते गन्धवत्यलकावते यशोवतेत्यष्टदेवपुरी विराजते इंद्राग्नियमनिर्दिवर्णवायुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोकालोकाचलवलयिते लवणेक्षुसुरासर्पितशिक्षेरशुद्धोदकाख्य सप्तार्णवपरिवृते जम्भूप्लक्ष कुशक्रौञ्च शाकशाल्मलिपुष्पराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलयसख्य अदृक्षद्विन्ध्यपारयात्राख्य सप्तकुलपर्वत विराजिते भारतकिम्पुरुषहारीणावृतपत्राश्वयुतकमालक हिरण्यकरमणकगुरुवर्षाख्य नववर्षाणां मध्ये भरतवर्षे इन्द्रकसेरुताम्रकभस्ति पुन्नाकगन्धर्व सौम्यवर्णभराख्य नवखण्डानां मध्ये भरतखण्डे मम अनेकजन्मसु यः जन्म निचायेतत् क्षणपर्यन्तं बाल्ययौवनकौमारवार्धकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त क्षयार्थं दश पूर्वेषां दशापरेषां मत्वंस्यानां मातृवंस्यानां सर्वेषां पितॄणां कुम्भीपाकलोहितधामातपसङ्घातकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तिलैः सूर्यमण्डलपर्यन्तं कृतरासेर्वर्षसहस्रावधाने एकैक तिलापकर्षणक्रमेण सर्वरास्यपकर्षणसंहितकाले श्रीहरिलोके निवाससित्यर्थं त्रिगणीकृत अग्निष्टोम अतिरात्राप्तोर्यामशान्तपणवाजपेयपौण्डरीकाश्वमेधाधि शतकृतपुण्यफलावाप्यर्थम् आमोदप्रमोदसम्मोदवैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्यपदमिति चतुर्विध मोक्षफलसित्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य परव्यूह विभव अन्तर्यामि अर्चावतार स्वरूपस्य श्री भूनीलासमेत श्री श्रीनिवास स्वामिनः श्री विखनोमनीन्द्रमदानसारविर्भृक्वादिभिर्मन्वादिभिर्वशिष्टादिभिः दिव्य महर्षिभिः रिक्त गुह्य धर्म पुराण इतिहास कल्पोक्त सकल फलावाप्यर्थं कन्यादानं करिष्ये। ओम अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रशार्ङ्गकौमोदकी नन्दकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस भगवतशास्त्रोक्तमार्गेण आङ्गीरसभारहस्पत्य भारद्वाजत्रयार्हेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य परव्यूह विभव अन्तर्यामि अर्चावतार रूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रे आङ्गीरसभारहस्पत्य भारद्वाजत्रयार्हेय प्रवरान्वित भारद्वाजगोत्रोद्भवस्य जगत्कारणभूषस्य मूलप्रकृति
स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो क्षयाति वशात् उत्पत्ति स्थितिलय कारणकोशस्य श्रीमहाविष्णोः परवासुदेव शर्मणः पौत्राय आङ्गीरसवारहस्पत्य भारद्वाजत्रकारुषेय प्रवरान्विता भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुट मकुट मणिगण विजृंभित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शर्मणः पुत्राय आङ्गीरसवारहस्पत्य भारद्वाज त्रकारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय पीठहार केयूर दिव्याभरण भूषिताय दिव्य पीतांबरधराय दिव्यमाल्योभिशोभिताय निजावताराय स्वर्ण गरुड़ वाहनारूढ़ाय अचिंत्य दिव्याद्भुत नित्य यौवन स्वाभाव लावण्य तेजो रुद्राकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासौ जाताय श्री श्रीनिवास परब्रह्मणे वराय ऋग्यजुस्सामाधर्वण सकल वेदाध्यायिनीं भार्गवत्स्यवन आपनमान औरवैदल पंचानुषेय प्रवरान्वित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना सम्मोहन संसीमित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अयोनिजां भृगो संगल्पतनयां उत्तर फल्गुनी नक्षत्रे कन्या रासौ जातायां श्री श्रीदेवी नाम्नीमिमां कन्यां दास्यामि ऋग्यजुस्सामाधर्वण सकल वेदाध्यायिनीं काश्यप आवत्सारणी ध्रुवत्रकारुषेय प्रवरान्वित काश्यपसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना सम्मोहन संसीमित पादारविन्दां श्री महाविष्णोः अत्यंत मनोहरीं अत्यंत सौंदर्यवतीं बहु श्यामलांगीं कश्यप प्रजापतेः संकल्पतनयां रेवती नक्षत्रे मीनरासौ जातायां श्री भूदेवी नाम्नीमिमां कन्यां दास्यामि कन्यां कनक संपन्नां कनकाभरणैर्युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोकजगेदशया कन्यां सालंकृतां साध्वीं सुशीलाय सुमेधजेत् प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्वभूता साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु।
प्रजापतिः सोमगुं राजानमसृजत तन्त्रयो वेदा अन्वसृत्यन्ता तान् हस्ते कुरुता अथः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षकहेतवे कंठे बध्नामि सुभगे साजीव शरदः शतम् श्रीदेव्यै नमः माङ्गल्यधारण मुहूर्त सुमुहूर्त अस्तु प्रजापतिः सोमगुं राजानमसृजत तन्त्रयो वेदा अन्वसृत्यन्ता तान् हस्ते कुरुता अथः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षकहेतवे कंठे बध्नामि सुभगे रक्षध्वं भुवनत्रयम् भूदेव्यै नमः माङ्गल्यधारण मुहूर्त सुमुहूर्त अस्तु వెలయుని కళ్యాణ వేదిగా వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి యౌవనపు యాగము చేసెనతడు వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి యౌవనపు యాగము చేసెనతడు వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి యౌవనపు యాగము చేసెనతడు మలయుని నాభి హోమపు గుండమునను నెలకొన్న విరహాగ్ని నిండాబోసి పొలయుని నిట్టూరు పుల విసరుచును పొలయుని నిట్టూరు పుల విసరుచును ఒలుకు చెమటల నాహుతి ఓసెనతడు పొలయుని నిట్టూరు పుల విసరుచును ఒలుకు చెమటల నాహుతి ఓసెనతడు వెలయుని కళ్యాణ వేదిగా మతి నుండి కలికి యౌవనపు యాగము చేసెనతడు కదిసి నీనెన్నడిమి గగనమునందు పొదలిన యారనే పొగనిండగా కదిసి నీనెన్నడిమి గగనమునందు పొదలిన యారమే పొగనిండగా हृदयगं सहभवनकेति स्वाहा त्वमग्ने अयास्ययासन मनसाहितः अयासन हव्यमोहितेयानो देहिमे स्वाहा ओं भूस्वाहा ओं भवस्वाहा ओं स्वस्वाहा ओं भूर्भुवस्वस्वाहा अदितेन्वमग्रस्थाः अनुमतेन्वमग्रस्थाः सरस्वतेन्वमग्रस्थाः देवसमितप्रासामीः
अस्य देवदेवस्य भगवतो नारायणस्य श्रीभूनिनाथ समेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यक्रमणे औपासनाग्नौ लाजहोमं होष्ये अदितेन मन्यस्वा अनवतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमेत प्रसुमा इमान् लाजानामित्यभिघार्या ॐ इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् यन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा इमान् लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् यन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषास्त्वायुषो दोषधीनागुम्रसेनोत्पद्यन्यस्य सुष्मेनोधस्ताममृतागुम् अने विश्वाभुतत्वया वयं धारापुतन्या इव अतिगाहेमहेद्विषः ॐ इमान् लाजानावपामि समृद्धिकरान् मम तुभ्यं च संवननां तदग्निरनुमन्यताम् यन्नार्युबभ्रूतेऽग्नौ लाजानावपन्ति दीर्घायुरस्तु मे पतिरेधन्ताम् ज्ञातयो मम स्वाहा ॐ भूस्वाहा ॐ भवस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा अदितेन्वमग्रस्ताः अन्मदेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदप्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यक्रमणे औपासनाग्नौ सर्वप्रायश्चित्तार्थमतो देवादिषट्वैष्टभवमं होष्ये अदितेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविदप्रसुमः ॐ अतो देवा अवन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः स्वाहा यदं विष्णुर्विचक्रमे त्रेधानधरेवनं समूढमस्य भागं सुरे स्वाहा त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन् स्वाहा विष्णो कर्माणि पश्यतगतो व्रतानि पस्पशे इन्द्रस्य इत्यस्य घा स्वाहा तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यः दिवे विचक्षुरादरग् स्वाहा तद्विप्रासोऽपि मन्यमोजाग्रवागं सस्यमिन्धरे विष्णोर्यत्परमं पदग् स्वाहा ॐ भूस्वाहा ॐ भवस्वाहा ॐ स्वस्वाहा ॐ भूर्भुवस्वस्वाहा अदितेन्वमग्रस्ताः नवतेन्वमग्रस्ताः सरस्वतेन्वमग्रस्ताः देवसविदः प्रासामीः अस्य देवदेवस्य भगवतो नारायणस्य श्रीपदे पुरुषोत्तमस्य श्रीभूनिलासमेत श्रीनिवासस्वामिनः वैवाहिकमहोत्सवाख्यक्रमणे औपासनाग्नौ कर्मसात्कुञ्जार्थं उपरिष्टादन्तहोमं होष्ये अदितेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवसविदप्रसुमा यदस्य कर्मणोऽतिरेकं यत्पान्योनभिहाकरम् अग्निस्वस्पृष्टकृत्युक्तान् सर्वकृष्टकं सुनङ्गलोतु स्वाहा अग्नये स्पृष्टकृते धूतहुताहुतीनां कामानागं समर्थयित्रे स्वाहा अग्नये स्वाहा अग्नये नादाय स्वाहा अग्नये नपतये स्वाहा प्रजापतये स्वाहा इंद्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादिष्टकं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा अग्नये स्पृष्टकृते स्वाहा वास्तवपदे नमो वास्तवपदये स्वाहा जन्म आत्मनो मिन्दाभवदग्निस्तत्पनदाः आर्जातवेदाभिचर्षणि स्वाहा पुनरग्निश्चक्षुर्धातुरिन्द्रो बृहस्पतिः पुनर्मे अश्विनायुञ्चक्षुरादत्तमक्षो स्वाहा इष्टेभ्य स्वाहा वषडनिष्टेभ्य स्वाहा भेषदृष्ट्यै स्वाहा निष्कृत्यै स्वाहा दवराध्यै स्वाहा देवीभ्य स्वाहा तनूभ्य स्वाहा आर्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा ये धोस्येधि श्रीमहि स्वाहा समिधतेजोषितेजोमयधेहि स्वाहा यमस्य धीमहि मृत्योर्मेवाहि स्वाहा सूर्यस्य धीमहि चक्षुर्मेवाहि स्वाहा सोमस्य धीमहि चित्तमेवाहि स्वाहा वायोर्धीमहि प्राणान्मेवाहि स्वाहा ब्रह्मणो धीमहि बुद्धिमेवाहि स्वाहा सप्तदे अग्ने सप्त सप्तदिक्वा सप्तर्षे सप्तधाम प्रजानि सप्तहोत्रा सप्तधात्वा यदन्त सप्तयो नीरापनत्वा कृतेन स्वाहा तथान विद्वान् नष्टभृतेन पूर्णमाहुतिं मनसा प्रजापतये स्वाहा अग्निर्भक्तं वेदभक्तं जौर्भक्तं पृथिवी भक्तं वोषधे वनस्पतिगन्धर्वाप्तश्चैव भक्तं अग्निर्जैनं वेद जैनं जौर्जैनं पृथिवी जैनं वोषधे वनस्पतिगन्धर्वाप्तश्चैव जैनं समन्दाम्बरिहरहविषा कृतेन समादित्यैर्वसुभिः सम्मरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरङ्क्तां दिव्यं नभो गच्छतु यत्स्वाहा आद्यशेषं
ఇంద్రాయ జుహోమి స్వాహా ఆద్యశేషం ఇంద్రాయ జుహోమి స్వాహా అగ్నిస్తృప్యదో వేదస్తృప్యదో తృప్యదో పృథివీతృప్యదో మహాద్యాస్తృప్యంతాం ఓషధి వనస్పతి గంధర్వాప్త్రసశ్చైవ తృప్యంతాం మే దక్షిణదప్పితర్పితా మహాప్రపదామహాశ్చాక్షయ్యమస్తృప్యంతాం అదితేన్మమగ్స్తాః హనుమదేన్మమగ్స్తాః సరస్వతేన్మమగ్స్తాః దేవసవిదప్రాసామీః ఆవాహన దేవతాభ్యో నమః యదాసకం యదాస్థానం ప్రవేశయామి పవిత్రమసి పవిత్రం మే భూయాత్ స్వాహా పూర్ణమసి పూర్ణం మే భూయాత్ స్వాహా సదసదం మే భూయాత్ స్వాహా ఓం వరిశిష్టాగక్వరేష్టోగ్రమవధీంద్వేషం అపావధీగ స్వాహా ఊర్ధ్వం యజ్ఞం నయదమ్మాజీక్వర్ధమత్రమేధామశ్వన్ పృథివ్యా దివో వా విష్ణవతమా పృథివ్యా స్వాహా పశ్చిమదః పరిధిమపనయా దక్షిణదః పరిధిమపనయా ఉత్తరదః పరిధిమపనయా పశ్చిమదో విష్ణో సదనమసి దక్షిణదో విష్ణో సదనమసి ఉత్తరదో విష్ణో సదనమసి ప్రాచ్యాం విష్ణో సదనమసి సర్వాణన్యాన్ ప్రసంఖ్యా ఆప్యాయంతామితి జుహోతి ఆప్యాయంతామాపవోషధయో మరుతాం పృషదయస్థ దివం గచ్చదతో నో వృష్టిమేరయ స్వాహా భూతిస్మాతేర్లభతే నిత్యకం సర్వయజ్ఞకృతం భవేత్ ఆదిత్య సోమో నమః త్రయాయుషం జమదగ్నే కశ్యప త్రయాయుషం యద్దేవానాం త్రయాయుషం తన్మే అస్తు త్రయాయుషాం దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్చసే త్రయాయుషాం ఆపోహిష్టామయో భవస్థానపూర్తే తథాతనా మహేరణాయ చక్షసే యో వశివతమోరసస్తస్య భార్గతే హనః ఉషతేర్వ మాతరః తస్మా అరంగమామవో యస్య క్షయా జన్వధ ఆపో జనయథా యత్తేగ్నే తేజస్తేనాహం తేజస్మి భూయాసం యత్తేగ్నే వర్చస్తేనాహం వర్చస్మి భూయాసం యత్తేగ్నే హరస్తేనాహం హరస్మి భూయాసం మయ మేధాం మయ ప్రజాం మయజ్ఞస్తేజో దధాత మయ మేధాం మయ ప్రజాం మయేంద్రయేంద్రయం దధాత మయ మేధాం మయ ప్రజాం మయ సూర్యో భ్రాజో దధాతే మంత్రహీనం క్రియాహీనం భక్తహీనం హుదాసనాయ కృందమయా దేవ పరిపూర్ణం తదస్తే ప్రాయశ్చిత్తాని శేషాని హోమకర్మాత్మకాని మయి తాని శేషాపజేషానాం కృష్ణానుస్మరణం బ్రహ్మ కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యత్సకలం పరస్మై నారాయణాయేతి సమర్పయామి సర్వం శ్రీమన్నారాయణాయేతి సమర్పయామి బ్రహ్మణే నమః సోమాయ నమః యదా సుఖం యదా స్థానం ప్రవేశయామి అగ్నిపురుషాయ నమః ఆజ్యోపహారం నివేదయామి అగ్నిపురుషాయ నమః సర్వోపచారాన్ సమర్పయామి భగవత్ సమారోపణం సర్వం శ్రీనివాసార్పణమస్తు యజ్ఞేశ్వరాయ నమః యథాసుఖం యథాస్థానం ప్రవేశయామి శోభనార్థం క్షేమాయ పునరాగమనాయ చ సర్వం శ్రీభూనీలాసమేత శ్రీనివాసార్పణమస్తు సర్వం శ్రీకృష్ణార్పణమస్తు
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. विना वेङ्कटेशं ननाथो ननाथः, सदा वेङ्कटेशं स्मरामि स्मरामि. हरे वेङ्कटेश प्रसीद प्रसीद, प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ. ఓ